श्रीललितासहस्रनामस्तोत्रम् ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं। ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं। श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाहचलन्मीनाभलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्भक्षितकच्छपि मन्दस्मितप्रभापूरमज्जत्कावेशमानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालिलताफलकुचद्वयी लक्षरोमलताधारता समुन्नेयमध्यमा स्तनभारदलन्मध्यपट्टबन्धवलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरशनादामभूषिता कामेशज्ञातसौभाग्यमार्दगोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिका गूढगुल्फा पूर्वपृष्ठजयिष्णुप्रपदान्विता नखतीथितिसञ्छन्ननमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळीमन्दगमना महालावण्यसेवती सर्वारुणालवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता गिरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्निप्राकारमध्यगा
भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचितविषङ्गवधतोषिता विशुक्रप्राणहरणवाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वरा महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षिता भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धसभण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा हरनेत्राग्निसन्दग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठाधक्कटिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचिषट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विशचन्तुतनीयसी भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयग्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरक्षया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डवसाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा
पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तेजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्तसिन्दूरे कृतपादाब्जधूलिका सकलागमसन्दोहसुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणीरस्या रणत्किङ्किणिमेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयबुद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका तरुणीतापसाराध्या तनुमध्यातमोपहा चितिस्तत्पदलक्ष्यार्धा चिदेकरसरूपिणी स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्थशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लादकौमुदी भक्तहार्दतमो भेदभानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टाशिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजबृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीममहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी
कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिधृतिः शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रो शोभनासुरनायिका कालकण्ठी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वस्ता पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णाषडानना मज्जासंस्थाहंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजाचिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी डाडिनी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करीभूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा फालस्थेन्द्रधनुप्रभा हृदयस्तारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यरागान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी
त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ज्ञानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्तिः ज्ञानशक्तिः क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजाजैत्री लोकयात्राविधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभागतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजकृपा राजपीठनिवेशितनिजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमतीमही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याभिचन्द्रिका भक्तचित्तकेकिघना घना रोगपर्वतदम्भोळिर्मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्रयम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यक्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी यस्तराज्यधूः त्रिपुरेशी जयच्छेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक्कामरूपिणी कलानिधिः काव्यकला रसज्ञारससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्थिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी
ఛందస్సారా శాస్త్రసారా మంత్రసారా తలోదరి ఉదారకీర్తిరుద్దామ వైభవావర్ణరూపిణి జన్మ మృత్యుజరా తప్త జన విశ్రాంతిదాయిని సర్వోపనిషదుద్ఘుష్టా శాంతతీత కళాత్మికా గంభీరా గగనాంతస్థా గర్వితా గానలోలుపా కల్పనారహితా కాష్ఠా కాంతా కాంతార్థ విగ్రహ కార్యకారణ నిర్ముక్త కామకేళితరంగిత కనత్కనకతాటంకా లీలా విగ్రహధారిణి అజాక్షయ వినిర్ముక్త ముగ్ధా క్షిప్రప్రసాదిని అంతర్ముఖ సమారాధ్య బహిర్ముఖ సుదుర్లభ త్రయీ త్రివర్గ నిలయా త్రిస్థా త్రిపురమాలిని నిరామయా నిరాలంబా స్వాత్మా రామా సుధాశ్రుతి సంసార పంక నిర్మగ్న సముద్ధరణ పండిత యజ్ఞప్రియా యజ్ఞకర్త్రీ యజమాన స్వరూపిణి ధర్మాధారాధనాధ్యక్ష ధనధాన్య వివర్ధిని విప్రప్రియా విప్రరూపా విశ్వభ్రమణకారిణి విశ్వగ్రాసా విద్రుమాభా వైష్ణవీ విష్ణురూపిణి అయోనిర్యోని నిలయా కూటస్థాకులరూపిణి వీరగోష్ఠీ ప్రియా వీరా నైష్కర్మ్యానాదరూపిణి విజ్ఞానకలనా కల్యా విదగ్ధా బైందవాసన తత్వాధికా తత్వమయీ తత్వమర్థస్వరూపిణి సామగాన ప్రియా సౌమ్యా సదాశివకుటుంబిని సవ్యాపసవ్య మార్గస్థా సర్వాపద్వినివారిణి స్వస్థా స్వభావ మధురా ధీరా ధీర సమర్చిత చైతన్యార్ఘ్య సమారాధ్య చైతన్య కుసుమ ప్రియా సదోదితా సదా తుష్ట తరుణాదిత్య పాటల దక్షిణా దక్షిణారాధ్య దరస్మేర ముఖాంబుజ కౌళినీ కేవలానర్ఘ కైవల్య పదదాయిని స్తోత్ర ప్రియా స్తుతిమతి శృతి సంస్తుత వైభవ మనస్విని మానవతి మహేషీ మంగళాకృతి విశ్వమాతా జగద్ధాత్రీ విశాలాక్షి విరాజిని ప్రగల్భా పరమోదారా పరామోదా మనోమయీ వ్యోమకేశీ విమానస్థా వజ్రిణీ వామకేశ్వరి పంచయజ్ఞ ప్రియా పంచప్రేత మంచాధిశాయిని పంచమే పంచభూతేశీ పంచసంఖ్యోపచారిణి శాశ్వతీ శాశ్వతైశ్వర్యా శర్మదా శంభుమోహిని ధరాధర సుధాధన్యా ధర్మిణీ ధర్మవర్ధిని లోకాతీతా గుణాతీతా సర్వాతీతా శమాత్మికా బంధూక కుసుమ ప్రక్షా బాలా లీలా వినోదిని సుమంగళీ సుఖకరీ సువేషాఢ్యా సువాసిని సువాసిన్యచ్చన ప్రీతా శోభనా శుద్ధమానస బిందుతర్పణ సంతుష్టా పూర్వజా త్రిపురాంబికా దశముద్రా సమారాధ్యా త్రిపురా శ్రీవశంకరీ జ్ఞానముద్రా జ్ఞానగమ్యా జ్ఞానజ్ఞేయస్వరూపిణి యోనిముద్రా త్రిఖండేశీ త్రిగుణాంబా త్రిగోణగా అనఘాద్భుత చారిత్ర వాంఛితార్థప్రదాయిని అభ్యాసాతిశయజ్ఞాతా షడధ్వాతీతరూపిణి అవ్యాజకరుణామూర్తిరజ్ఞానధ్వాంతదీపికా ఆబాలగోపవిదితా సర్వానుల్లంఘ్య శాసన శ్రీచక్రరాజనిలయా శ్రీమత్త్రిపురసుందరీ శ్రీశివాశివశక్త్యైక్యరూపిణీ లలితాంబికా ఏవం శ్రీలలితాదేవ్యాः నామ్నాం సాహస్రకం జగుః इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललिता रहस्यनाम साहस्रस्तोत्रकथनं नाम द्वितीयोऽध्यायः समाप्तः। अथ श्रीललितासहस्रनामस्तोत्र फलश्रुतिः इत्येतन्नाम साहस्रं कथितं ते घटोद्भवा रहस्यानां रहस्यं च ललिता प्रीतिदायकं सर्वापमृत्युशमनं कालमृत्युनिवारणं सर्वज्वरात्तिशमनं दीर्घायुष्यप्रदायकं
अनेन सदृशं स्तोत्रं न भूतं न भविष्यति सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं पुत्रप्रथमपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषात् श्रीदेव्याः स्तोत्रं प्रीतिविधायकम् जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत् विद्यां जपेत् सहस्रं वा त्रिशतं शतमेव वा रहस्यनाम साहस्रम् इदं पश्चात् पठेन्नरः जन्ममध्ये सकृच्छापि ययेतत्पठते सुधीः तस्य पुण्यफलं वक्ष्ये शृणुत्वं कुम्भसम्भवा गङ्गादिसर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे कोटिः सुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु यः कोटिं हयमेधानाम् आहरेद्गाङ्गरोधसि आचरेत्कूपकोटिर्यो निर्जले मरुभूतले दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनं श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान् तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम् रहस्यनाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्यनाम साहस्रे नामैकमपि यः पठेत् तस्य पापानि नश्यन्ति महान्त्यपि न संशयः नित्यकर्मानुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम् बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भवा अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने तन्निवर्त्यमघं कर्तुं नालं लोकाश्चतुर्दश यश्चक्रानाम साहस्रं पापहानिमभीप्सति स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते भक्तो यः कीर्तये नित्यम् इदं नाम सहस्रकम् तस्मै श्रीललितादेवी प्रीताभीष्टं प्रयच्छति अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति नित्यं संकीर्तनासक्तः कीर्तयेत् पुण्यवासरे संक्रान्तौ विषुवे चैव स्वजन्मत्रितये जने नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे कीर्तयेन्नाम साहस्रं पौर्णमास्यां विशेषतः पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकां पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम् सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः ज्वरार्तिं शिरसिं स्पृष्ट्वा पठेन्नाम सहस्रकम् तत्क्षणात् प्रशमं याति शिरस्तोदो ज्वरोऽपि च सर्वं व्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्मजपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात् जलं सम्मन्त्र्य कुम्भस्थं नाम साहस्रतो मुने अभिषिञ्चेद्ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात् सुधासागरमध्यस्थां ध्यात्वा श्रीललिताम्बिकां यः पठेन्नाम साहस्रं विषं तस्य विनश्यति वन्ध्यानां पुत्रलाभाय नाम साहस्रमन्त्रितं नवनीतं प्रदद्यात्तु पुत्रलाभं भवेद्ध्रुवम् देव्याः पाशेन सम्बद्धाम् आकृष्टामङ्कुशेन च ध्यात्वा भीष्टां स्त्रियं रात्रौ जपेन्नाम सहस्रकम् आयाति स्वसमीपं सा यद्यप्यन्तः पुरं गता राजाकर्षणकामश्चेत् राजा वसधदिङ्मुखः त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवस्येन तुरङ्गं वामतङ्गजम् आरुह्यायाति निकटं दासवत्प्रणिपत्य च तस्मै राज्यं च कोशं च
ददात्येव वशङ्गतः रहस्यनाम साहस्रम् यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्येल्लोकत्रयम् मुने यस्त्विदम् नाम साहस्रम् सकृत्पठति भक्तिमान् तस्य ये शत्रवस्तेषाम् निहन्ति शरभेश्वरः यो वाभिचारम् कुरुते नाम साहस्रपाठके निर्वर्त्य तत्क्रियाम् हन्यात् तं वै प्रत्यङ्गिरा स्वयम् ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम् तानन्धान् कुरुते क्षिप्रम् स्वयम् मार्ताण्डभैरवः धनं यो हरते चोरो नाम साहस्रजापिनः यत्र यत्र स्थितं वापि क्षेत्रपालो निहन्ति तम् विद्यासु कुरुते वादम् यो विद्वान्नाम जापिना तस्य वाक्स्तम्भनं सद्यः करोति न कुलेश्वरी यो राजा कुरुते वैरम् नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरेत् स्वयम् यः पठेन्नाम साहस्रम् षण्मासं भक्तिसंयुतः लक्ष्मीचाञ्चल्यरहिता सदा तिष्ठति तद्गृहे मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः यस्त्वेकवारं पठति पक्षमाक्रमतन्द्रितः मुह्यन्ति कामवशगाः मृगाक्षस्तस्य वीक्षणात् यः पठेन्नाम साहस्रम् जन्म मध्ये शतुर्नरः तद्दृष्टिगोचरात् सर्वे मुच्यन्ति सर्वकिल्बिषैः यो वेत्ति नाम साहस्रम् तस्मै देयम् द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पात्रं विदुर्बुधाः तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः वसुतुल्यः स विज्ञेयः तस्मै दत्तं निरर्थकम् परीक्ष्य विद्या विदुषः तेभ्यो दद्याद्विचक्षणः श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते देवता ललिता तुल्या यथा नास्ति घटोद्भवा रहस्यनाम साहस्रतुल्या नास्ति तथा स्तुतिः लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम् समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी बहुनाकृतिमुक्तेन शृणुत्वं कुम्भसम्भवा नानेन सदृशं स्तोत्रम् सर्वतन्त्रेषु विद्यते तस्मादुपासको नित्यम् कीर्तयेदिदमादरात् येभिर्नाम सहस्रैस्तु श्रीचक्रं योच्चयेत् सकृत् पद्मैर्वा तुलसीपत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जातिकुसुमैः मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्दकेशरपाटलैः अन्यैः सुगन्धिकुसुमैः केतकीमाधवीमुखैः तस्य पुण्यफलं वक्तुम् न शक्नोति महेश्वरः सा वेत्ति ललिता देवी स्वचक्रार्चनजं फलम् अन्ये कथं विजानीयुः ब्रह्माद्या स्वल्पमेधसः प्रतिमासं पौर्णमास्याम् येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्थाम् अर्चयेत् परदेवताम् स एव ललितारूपः तद्रूपा ललिता स्वयम् न तयोर्विद्यते भेदो भेदकृत्पापकृद्भवेत् महानवम्यां यो भक्तः श्रीदेवीं चक्रमध्यगाम् अर्चयेन्नाम साहस्रैः तस्य मुक्तिः करे स्थिता यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवीं तस्य पुण्यफलं शृणु सर्वान् कामानवाप्नोति सर्वसौभाग्यसंयुतः पुत्रपौत्रादिसंयुक्तो भुक्त्वा भोगान्यधेप्सितान् अन्ते श्रीललितादेव्याः सायुज्यमतिदुर्लभम्
प्रार्थनेयं शिवाद्यैश्च प्राप्नोत्येव न संशयः। यः सहस्रं ब्राह्मणानां येभिर्नाम सहस्रकैः समर्च्य भोजयेद्भक्त्या पायसापूपषड्रसैः तस्मै प्रीणाति ललिता स्वसाम्राज्यं प्रयच्छति। न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते। निष्कामः कीर्तयेद्यस्तु नाम साहस्रमुत्तमम् ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनमाप्नोति यशोर्थी चाप्नुयाद्यशः। विद्यार्थी चाप्नुयाद्विद्याम् नाम साहस्रकीर्तनात्। नानेन सदृशं स्तोत्रम् भोगमोक्षप्रदम् मुने। कीर्तनीयमिदं तस्मात् भोगमोक्षार्थिभिर्नरैः। चतुराश्रमनिष्ठैश्च कीर्तनीयमिदं सदा। स्वधर्मसमनुष्ठान वैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते। नाम संकीर्तनं मुक्त्वा नृणां नान्यत्परायणम्। लौकिकाद्वचनान्मुख्यं विष्णुनामानुकीर्तनम्। विष्णुनामसहस्राच्च शिवनामैकमुत्तमम्। शिवनामसहस्राच्च देव्या नामैकमुत्तमम्। देवी नामसहस्राणि कोटिशः सन्ति कुम्भजा। तेषु मुख्यं दशविधम् नाम साहस्रमुच्यते। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। रहस्य नाम साहस्रम् मुख्यं दशश्रुतेष्वपि। तस्मात् संकीर्तये नित्यं कलिदोषनिवृत्तये। मुख्यं श्रीमातृनामेति न जानन्ति विमोहिताः। विष्णुनामपराः केचित् शिवनामपराः परे। न कश्चिदपि लोकेषु ललितानाम तत्परः। येनान्यदेवतानाम कीर्तितं जन्मकोटिषु। तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत्। नाम साहस्रपाठश्च तथा चरमजन्मनि। यथैव विरला लोके श्रीविद्याचारवेदिनः तथैव विरला लोके नाम साहस्रपाठकाः। मन्त्रराजजपं चैव चक्रराजार्चनं तथा। रहस्य नाम पाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम साहस्रं प्रीणयेद्यो महेश्वरीं। स चक्षुषा विना रूपं पश्येदेव विमूढतीः। रहस्य नाम साहस्रं चक्वा यस्सिद्धिकामुकः स भोजनं विना नूनं शून्यवृत्तिमभीप्सति। यो भक्तो ललिता देव्याः स नित्यं कीर्तयेदिदम्। नान्यथा प्रीयते देवी कल्पकोटिशतैरपि। तस्मात् रहस्य नामानि श्रीमातुः प्रयतः पठेत्। इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवा। नाविद्यावेदिने ब्रूयात् न भक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यमिदं मुने। पशुतुल्येषु न ब्रूयात् जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय च तस्मै कुप्यन्ति योगिन्यो सोऽनर्थं सुमहान् स्मृतः। रहस्य नाम साहस्रं तस्मात् संगोपयेदिदम्। स्वातन्त्र्येण मया नोक्तं तवापि कलशोद्भवा। ललिता प्रेरणेनैव मयोक्तं स्तोत्रमुत्तमम्। कीर्तनीयमिदं भक्त्या कुम्भयोने निरन्तरम्। तेन तुष्टा महादेवी तवाभीष्टं प्रदास्यति। इत्युक्त्वा श्रीहयग्रीवः ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सद्यः पुलकितो भवतु। इति
श्री ब्रह्माण्डपुराणे उत्तरखण्डे श्री हयग्रीव अगस्त्य संवादे श्री ललिता रहस्य नाम साहस्रफलनिरूपणं नाम तृतीयोऽध्यायः समाप्तः। ओम तत्सत्। स्मरामि ललिता वदनारविन्दम् बिम्बाधरम् पृथुलमौक्तिकशोभिनादम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृगमदोज्ज्वलभालदेशम् प्रादर्भरामि ललिता भुजकल्पवल्ली रत्नाङ्गुलीयलसदङ्गुलि पल्लवाढ्या माणिक्यहेमवलयाङ्गद शोभमाना पुण्ड्रेक्षु चापकुसुमेषु श्रेणीर्दधाना प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतम् भवसिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशसुदर्शनलाङ्घनाढ्यम् प्रादस्तु मे परशिवाम् ललिता भवानी त्रय्यन्तवेद्य विभवा करुणानवद्या विश्वस्य सृष्टिविलयस्थिति हेतुभूता विश्वेश्वरीं निगमवाङ्मनसातिदूरा प्रादुर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगदां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यशोदपञ्चकमिदं ललिताम्बिकाया सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् यदास्तु मम मङ्गलदेवताया मुग्धामुहुं विदधति वदने मुरारे प्रेमस्तवा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियम् दिशतु सागरसम्भवाय आमीनाक्षमधिगम्य
ముదా ముకుందం ఆనందగంగమనివేగమనంగతంత్రం హరినీలమయీ విభాతి కామప్రదా భగవతో వికటాక్షమాలా కళ్యాణమావహతు మే కమలాలయాయ. కాలాంబుదాని దధితో రసికైటభారే ధారాధరే స్ఫురతి ఆచరితంకనేవ మాతుః సమస్త జగతాం మహనీయమూర్తి భద్రాణి మే దిశతు భార్గవనందనాయ ప్రాప్తం పదం ప్రథమదః ఖలు యత్ప్రభావాత్ మాంగళ్యభాజి మధుమాధిని మన్మథేన మయ్యాపదత్తదిహ మంకరమీక్షణార్థం మందాలసం చ మకరాలయ సంయతాయ. విశ్వామరేంద్రపద విభ్రమదానదక్షం ఆనందకేతురధికం మురవిద్విషోపి ఈశన్నిషీదదు మై క్షణమీక్షణార్థం ఇందీవరోదర సహోదరమిందిరాయ ఇష్టావిశిష్టమతయోపి యయా దయార్ద్ర దృష్ట్యా త్రివిష్టపదం సులభం లభంతే దృష్టి ప్రకృష్ట కమలోదర దీప్తిరిష్ణా పుష్టిం కృషిష్ట మమ పుష్కర విస్తరాయ. దయానుపవనో ద్రవిణాంబుధారా అస్మిన్న కించన విహంగశిశౌ విషణ్ణే దుష్కర్మ ధర్మమపనీయ చిరాయ దూరం నారాయణ ప్రణయిని నయనాంబువాహ గీదేవదేతి గరుడధ్వజ సుందరీతి శాకంభరీతి శశిశేఖర వల్లభేతి సృష్టిస్థితి ప్రళయకేలిషు సంస్థితాయ తస్యై నమస్త్రిభువనైక గురో తరుణ్యై. श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सत्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीगरिमा
నమోస్తు నారాయణ వల్లభాయ. నమోస్తు హేమాంబుజ పీఠికాయై నమోస్తు భూమండల నాయికాయై నమోస్తు దేవాదిదయాపరాయై నమోస్తు శార్దాయుధ వల్లభాయై నమోస్తు దేవి భృగునందనాయై నమోస్తు విష్ణోరురచిత్రితాయై నమోస్తు లక్ష్మీ కమలాలయాయై నమోస్తు దామోదర వల్లభాయై. నమోస్తు కాంతే కమలేక్షణాయై నమోస్తు భూత్యై భువన ప్రసూత్యై నమోస్తు దేవాది విరచితాయై నమోస్తు నందాత్మజ వల్లభాయై సంపత్కరాణి సకలేంద్రియనందనాని సామ్రాజ్యదాన విభవాని సరోరుహాక్షి త్వద్వందనాని దురితాహరణోద్యరాని మామేవ మాతరనిశం కలయంతు మాన్యే. యత్కటాక్ష సముపాసనా విధి సేవకస్య సకలార్థ సంపద సంతనోతి వచనాంగమానసై త్వాం మురారి హృదయేశ్వరీం భజే సరసిజ నిలయే సరోజహస్తే ధవళతమాం సుగంధమాల్య శోభే భగవతి హరివల్లభే మనోజ్ఞే త్రిభువనభూతికరి ప్రసీదమహ్యం. దిగ్గస్తి దిక్కనక కుంభముఖావసృష్ట స్వర్వాహిని విమల చారుజలాప్లుతాంగి ప్రాతర్నమామి జగదాం జననీమశేష లోకాధినాథ గృహిణీ అమృతాభిపుత్రీ. కమలే కమలాక్ష వల్లభే త్వం కరుణాపూరతరంగితైరపాంగైః అవలోకయ మామ కించనానాం ప్రథమం పాత్రం కృత్రిమం దయాయ. త్రిభువనమాత
भवन्ति ते भुवि बुधभाविताशया भवन्ति ते भुवि बुधभाविताशया